स्त्री पुरुषोत्तमयोग स्त्री भगवानुवाच ऊर्ध्वमूलमधस्ताखमस्मत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवरधा विषयप्रवालः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमस्पेह तथोपलभ्यते नन्तो न चाति न च सम्प्रतिष्ठा अस्मत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तथा पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवरति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः दम्भेर्विमुक्ता सुखदुःख